एकाक्षरं ब्रह्म यदुक्तं ब्रह्मवादिभिः शरीरं तस्य वक्ष्यामि स्थानकालत्रयं तथा तत्र वेदास्त्रयः प्रोक्ता लोका वेदास्त्रयोऽग्नयः तिस्रो मात्रार्धमात्रा च प्रत्यत्रस्य शिवस्य तत् ऋग्वेदो गार्हपत्यं च पृथिवी ब्रह्म एव च अकारस्य शरीरं तु व्याख्यातं ब्रह्मवादिभिः यजुर्वेदोऽन्तरिक्षं च दक्षिणाग्निस्तथैव च विष्णुश्च भगवान् देव उकार परिकीर्तितः सामवेदस्तथा द्यौश्च हवनीयस्तथैव च ईश्वरः परमो देवो मकारः परिकीर्तितः ओमित्येकाक्षरं ब्रह्म यदुक्तं ब्रह्मवादिभिः शरीरं तस्य वक्ष्यामि स्थानकालत्रयं तथा तत्र वेदास्त्रयः प्रोक्ता लोका वेदास्त्रयोऽग्नयः तिस्रो मात्रार्धमात्रा च प्रत्यत्रस्य शिवस्य तत् ऋग्वेदो गार्हपत्यं च पृथिवी ब्रह्म एव च अकारस्य शरीरं तु व्याख्यातं ब्रह्मवादिभिः यजुर्वेदोऽन्तरिक्षं च दक्षिणाग्निस्तथैव च विष्णुश्च भगवान् देव उकार परिकीर्तितः सामवेदस्तथा द्यौश्च हवनीयस्तथैव च ईश्वरः परमो देवो मकारः परिकीर्तितः ओमित्येकाक्षरं ब्रह्म यदुक्तं ब्रह्मवादिभिः शरीरं तस्य वक्ष्यामि स्थानकालत्रयं तथा तत्र वेदास्त्रयः प्रोक्ता लोका वेदास्त्रयोऽग्नयः तिस्रो मात्रार्धमात्रा च प्रत्यत्रस्य शिवस्य तत् ऋग्वेदो गार्हपत्यं च पृथिवी ब्रह्म एव च अकारस्य शरीरं तु व्याख्यातं ब्रह्मवादिभिः यजुर्वेदोऽन्तरिक्षं च दक्षिणाग्निस्तथैव च विष्णुश्च भगवान् देव उकार परिकीर्तितः सामवेदस्तथा द्यौश्च हवनीयस्तथैव च ईश्वरः परमो देवो मकारः परिकीर्तितः।